श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। हनुमद्वचनं श्रुत्वा लंका सा कामरूपिणी हनुमद्वचनं श्रुत्वा लंका सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् उवाच वचनं क्रुद्धा परुषं पवनात्मजम् हनुमद्वचनं श्रुत्वा लंका सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतीक्षा दुर्धर्ष रक्षामि नगरीमिमाम् आज्ञा प्रतीक्षा दुर्धर्ष रक्षामि नगरीमिमाम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतीक्षा दुर्धर्ष रक्षामि नगरीमिमाम्। न शक्या माम् अवज्ञाय प्रवेष्टुं नगरी त्वया न शक्या माम् अवज्ञाय प्रवेष्टुं नगरी त्वया अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया न शक्या माम् अवज्ञाय प्रवेष्टुं नगरी त्वया अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया। अहं हि नगरी लंका स्वयमेव प्लवङ्गमा अहं हि नगरी लंका स्वयमेव प्लवङ्गमा सर्वतः परिरक्षामि ह्येतत्ते कथितं मया सर्वतः परिरक्षामि ह्येतत्ते कथितं मया अहं नगरी लंका स्वयमेव प्लवङ्गमा सर्वतः परिरक्षामि ह्येतत्ते कथितं मया। लंकाया वचनं श्रुत्वा हनुमान् मारुतात्मजः लंकाया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितः शैल इवापरः यत्नवान् स हरिश्रेष्ठः स्थितः शैल इवापरः लंकाया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितः शैल इवापरः सतां श्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः सतां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आबभाष
आबभाषेथ मेधावी आबभाषेत मेधावी सत्त्ववान् प्लवगर्षभः सत्त्ववान् प्लवगर्षभः आबभाषेथ मेधावी आबभाषेत मेधावी सत्त्ववान् प्लवगर्षभः सत्त्ववान् प्लवगर्षभः सतां श्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आबभाषेत मेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्काम् द्रक्ष्यामि नगरीं लङ्कां साटप्राकारतोरणाम् साटप्राकारतोरणां द्रक्ष्यामि नगरीं लङ्काम् द्रक्ष्यामि नगरीं लङ्कां साटप्राकारतोरणाम् साटप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे परं कौतूहलं हि मे इत्यर्थमिह सम्प्राप्तः इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे परं कौतूहलं हि मे द्रक्ष्यामि नगरीं लङ्कां साटप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे वनानि उपवनानिह वनानि उपवनानिह लङ्काया काननानि च लङ्काया काननानि च वनानि उपवनानिह वनानि उपवनानिह लङ्काया काननानि च लङ्काया काननानि च सर्वतो गृहमुख्यानि सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे द्रष्टुमागमनं हि मे सर्वतो गुहमुख्यानि सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे द्रष्टुमागमनं हि मे वनानि उपवनानिह लङ्काया काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी लङ्का सा कामरूपिणी तस्य तद्वचनं श्रुत्वा तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यम् भूय एव पुनर्वाक्यम् बभाषे परुषाक्षरम् बभाषे परुषाक्षरम् भूय एव पुनर्वाक्यम् भूय एव पुनर्वाक्यम् बभाषे परुषाक्षरम् बभाषे परुषाक्षरम् तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यम् बभाषे परुषाक्षरम् मामनिर्जित्य दुर्बुद्धे मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिता राक्षसेश्वरपालिता मामनिर्जित्य दुर्बुद्धे मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिता राक्षसेश्वरपालिता न शक्यमद्य ते द्रष्टुम् न शक्यमद्य ते द्रष्टुम् पुरीयं वानराधम पुरीयं वानराधम न शक्यमद्य ते द्रष्टुम् न शक्यमद्य ते द्रष्टुम् पुरीयं वानराधम पुरीयं वानराधम मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिता न शक्यमद्य ते द्रष्टुम् पुरीयं वानराधम ततः स हरिशार्दूलः ततः स हरिशार्दूलः तामुवाच निशाचरीम् तामुवाच निशाचरीम् ततः स हरिशार्दूलः ततः स हरिशार्दूलः तामुवाच निशाचरीम् तामुवाच निशाचरीम् दृष्ट्वा पुरीमिमां भद्रे दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथागतम् पुनर्यास्ये यथागतम् दृष्ट्वा पुरीमिमां भद्रे दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथागतम् पुनर्यास्ये यथागतम् ततः स हरिशार्दूलः तामुवाच निशाचरीम्
दृष्ट्वा पुरीमां भद्रे पुनर्यास्ये यथा गतम् ततः कृत्वा महानादम् ततः कृत्वा महानादम् सा वै लङ्का भयावहम् सा वै लङ्का भयावहम् ततः कृत्वा महानादम् ततः कृत्वा महानादम् सा वै लङ्का भयावहम् सा वै लङ्का भयावहम् तलेन वानरश्रेष्ठम् तलेन वानरश्रेष्ठम् ताडयामास वेगिता ताडयामास वेगिता तलेन वानरश्रेष्ठम् तलेन वानरश्रेष्ठम् ताडयामास वेगिता ताडयामास वेगिता ततः कृत्वा महानादम् सा वै लङ्का भयावहम् तलेन वानरश्रेष्ठम् ताडयामास वेगिता ततः स कपिशार्दूलः ततः स कपिशार्दूलः लङ्कया ताडितो भृशम् लङ्कया ताडितो वृषम् ततः स कपिशार्दूलः ततः स कपिशार्दूलः लङ्कया ताडितो भृशम् लङ्कया ताडितो वृषम् ननादसु महानादम् ननादसु महानादम् वीर्यवान् पवनात्मजः वीर्यवान् पवनात्मजः ननादसु महानादम् ननादसु महानादम् वीर्यवान् पवनात्मजः वीर्यवान् पवनात्मजः ततः स कपिशार्दूलः लङ्कया ताडितो वृषम् ननादसु महानादम् वीर्यवान् पवनात्मजः ततः संवर्तयामास ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः वामहस्तस्य सोऽङ्गुलीः ततः संवर्तयामास ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजघानैना मुष्टिनाभिजगानैना हनूमान् क्रोधमूर्छितः हनूमान् क्रोधमूर्छितः मुष्टिनाभिजघानैना मुष्टिनाभिजगानैना हनूमान् क्रोधमूर्छितः हनूमान् क्रोधमूर्छितः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजगानैनाम् हनूमान् क्रोधमूर्छितः स्त्रीचेति मन्यमानेन स्त्रीचेति मन्यमानेन नातिक्रोधः स्वयं कृतः नाभिक्रोधः स्वयं कृतः स्त्रीचेति मन्यमानेन स्त्रीचेति मन्यमानेन नातिक्रोधः स्वयं कृतः नाभिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण साधु तेन प्रहारेण विह्वलाङ्गी निशाचरी विह्वलाङ्गी निशाचरी सा तु तेन प्रहारेण साधु तेन प्रहारेण विह्वलाङ्गी निशाचरी विह्वलाङ्गी निशाचरी स्त्रीचेति मन्यमानेन नाभिक्रोधः स्वयं कृतः साधु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ पपात सहसा भूमौ विकृताननदर्शन विकृताननदर्शना पपात सहसा भूमौ पपात सहसा भूमौ विकृताननदर्शन विकृताननदर्शना ततस्तु हनुमान् प्राज्ञः ततस्तु हनुमान् प्राज्ञः तां दृष्ट्वा विनिपातिताम् तां दृष्ट्वा विनिपातिताम् ततस्तु हनुमान् प्राज्ञः ततस्तु हनुमान् प्राज्ञः तां दृष्ट्वा विनिपातिताम् तां दृष्ट्वा विनिपातिताम् पपात सहसा भूमौ विकृताननदर्शना ततस्तु हनुमान् प्राज्ञः
तां दृष्ट्वा विनिपातिताम् कृपां चचार तेजस्वी कृपां चकार तेजस्वी मन्यमानस्त्रियं तु ताम् मन्यमानस्त्रियं तु ताम् कृपां चकार तेजस्वी कृपां चकार तेजस्वी मन्यमानस्त्रियं तु ताम् मन्यमानस्त्रियं तु ताम् ततो वै भृशसंविघ्ना ततो वै वृषसंविघ्ना लङ्का सा गद्गदाक्षरम् लङ्का सा गद्गदाक्षरम् ततो वै वृषसंनिघ्ना ततो वै वृषसंविघ्ना लङ्का सा गद्गदाक्षरम् लङ्का सा गद्गदाक्षरम् कृपां चकार तेजस्वी मन्यमानश्रियं तु ताम् ततो वै वृषसंविघ्ना लङ्का सा गद्गदाक्षरम् उवाच गर्वितं वाक्यम् उवाच गर्वितं वाक्यम् हनुमन्तं प्लवङ्गमम् हनुमन्तं प्लवङ्गमम् उवाच गर्वितं वाक्यम् उवाच गर्वितं वाक्यम् हनुमन्तं प्लवङ्गमम् हनुमन्तं प्लवङ्गमम् प्रसीद सुमहाबाहो प्रसीद सुमहाबाहो त्राग्यस्व हरिसत्तम त्रायस्व हरिसत्तम प्रसीद सुमहाबाहो प्रसीद सुमहाबाहो त्राग्यस्व हरिसत्तम त्रायस्व हरिसत्तम उवाच गर्वितं वाक्यम् हनुमन्तं प्लवङ्गमम् प्रसीद सुमहाबाहो त्रायस्व हरिसत्तम समये सौम्य तिष्ठन्ति समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः सत्त्ववन्तो महाबलाः समये सौम्य तिष्ठन्ति समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम स्वयमेव प्लवङ्गम अहं तु नगरी लङ्का अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम स्वयमेव प्लवङ्गम समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम निर्जिताहं त्वया वीर निर्जिताहं त्वया वीर विक्रमेण महाबल विक्रमेण महाबल निर्जिताहं त्वया वीर निर्जिताहं त्वया वीर विक्रमेण महाबल विक्रमेण महाबल इदं च तथ्यं शृणु वै इदं च तथ्यं शृणु वै ब्रुवत्या मे हरीश्वर ब्रुवत्या मे हरीश्वर इदं च तथ्यं शृणु वै इदं च तथ्यं शृणु वै ब्रुवत्या मे हरीश्वर ब्रुवत्या मे हरीश्वर निर्जिताहं त्वया वीर विक्रमेण महाबल इदं च तथ्यं शृणु वै ब्रुवत्या मे हरीश्वर स्वयं भुवा पुरा दत्तम् स्वयं भुवा पुरा दत्तं वरदानं यथा मम वरदानं यदा मम स्वयं भुवा पुरा दत्तम् स्वयं भुवा पुरा दत्तं वरदानं यथा मम वरदानं यदा मम यदा त्वां वानरः कश्चिद् यदा त्वां वानरः कश्चित् विक्रमाद् वशमानयेत् विक्रमात् वशमानयेत् यदा त्वां वानरः कश्चिद् यदा त्वां वानरः कश्चित् विक्रमाद् वशमानयेत् विक्रमात् वशमानयेत् स्वयं भुवा पुरा दत्तं वरदानं यदा मम यदा त्वां वानरः कश्चित् विक्रमात् वशमानयेत् तदा त्वया हि विज्ञेयम् तदा त्वया हि विज्ञेयम् रक्षसां भयमागतम् रक्षसां भयमागतम् तदा त्वया हि विज्ञेयम् तदा त्वया हि विज्ञेयम् रक्षसां भयमागतम् रक्षसां भयमागतम् स हि मे
समयः सौम्य सहि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् प्राप्तोऽद्य तव दर्शनात् सहि मे समयः सौम्य सहि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् प्राप्तोऽद्य तव दर्शनात् तदा त्वया हि विज्ञेयम् रक्षसां भयमागतम् सहि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयं भुविहितः सत्यो स्वयं भुविहितः सत्यो न तस्यास्ति व्यतिक्रमः न तस्यास्ति व्यतिक्रमः स्वयं भुविहितः सत्यो स्वयं भुविहितः सत्यो न तस्यास्ति व्यतिक्रमः न तस्यास्ति व्यतिक्रमः सीता निमित्तं राज्ञस्तु सीता निमित्तं राज्ञस्तु रावणस्य दुरात्मनः रावणस्य दुरात्मनः सीता निमित्तं राज्ञस्तु सीता निमित्तं राज्ञस्तु रावणस्य दुरात्मनः रावणस्य दुरात्मनः स्वयं भुविहितः सत्यो न तस्यास्ति व्यतिक्रमः सीता निमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां रक्षसां चैव सर्वेषां विनाशः समुपस्थितः विनाशः समुपस्थितः रक्षसां चैव सर्वेषां रक्षसां चैव सर्वेषां विनाशः समुपस्थितः विनाशः समुपस्थितः तत्प्रविश्य हरिश्रेष्ठ तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालितां पुरीं रावणपालितां तत्प्रविश्य हरिश्रेष्ठ तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालितां पुरीं रावणपालितां विदस्त्व सर्वकार्याणि विधत्स्व सर्वकार्याणि यानि यानि वाञ्छसि यानि यानि वाञ्छसि विदस्त्व सर्वकार्याणि विधत्स्व सर्वकार्याणि यानि यानि वाञ्छसि यानि यानि वाञ्छसि रक्षसां चैव सर्वेषां विनाशः समुपस्थितः तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालिताम् विधत्स्व सर्वकार्याणि यानि यानि वाञ्छसि प्रविश्य शापोपहतां हरीश्वर प्रविश्य शापोपहतां हरीश्वर पुरीं शुभां राक्षसमुख्यपालितां पुरीं शुभां राक्षसमुख्यपालिताम् प्रविश्य शापोपहतां हरीश्वर प्रविश्य शापोपहतां हरीश्वरः पुरीं शुभां राक्षसमुख्यपालितां पुरीं शुभां राक्षसमुख्यपालिताम् दिदृक्षया त्वं जनकात्मजां सतीं दिदृक्षया त्वं जनकात्मजां सतीम् दिदृक्षया त्वं जनकात्मजां सतीं दिदृक्षया त्वं जनकात्मजां सतीम् विमार्ग सर्वत्र गतो यथा सुखम् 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 प्रविश्य शापोपहतां हरीश्वर पुरीं शुभां राक्षसमुख्यपालिताम् दिदृक्षया त्वं जनकात्मजां सतीम् विमार्ग सर्वत्र गतो यथा सुखम् इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे लङ्काधिदेवता विजयो नाम तृतीयः सर्गः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः जानकी जीवनस्मरणम् जानकी